कृष्ण ऑफ ऑल इंडिया रेडियो प्रेजेंट्स एम्प्लॉयमेंट न्यूज इयम् आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा प्रथमं मुख्याः वार्ताः प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना हैदराबादे भारतीय आरक्षि सेवा प्रशिक्षुभिः सह वार्ता कृता उक्तं तेन सदैव सतर्कता भवितव्या प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना कोविड ऊनविंशतेः महारोगस्य समये आरक्षिभिः कृतानि कार्याणि श्लाघितानि शंघाई संघटनस्य उपवेशने रक्षामंत्री राजनाथ सिंहः भारतस्य प्रतिनिधित्वं विदधाति सेना अध्यक्षः जनरल एमएम नरवाणा लद्दाखे नियंत्रण रेखायाः समीपवर्ती क्षेत्रस्य स्थितिं समीक्षितवान् भारतीयानां सैनिकानां मनोबलं उच्चं वर्तते उक्तं तेन अपि च कोविड ऊनविंशतेः स्वस्थीभूतामिति 77.15% सम्प्राप्तम् 30 लक्षात् अधिकाः जनाः स्वस्थाः जाताः इदानीं वार्ताः विस्तरेण प्रधानमन्त्रिणा श्रीनरेन्द्र मोदिना हैदराबादे भारतीय आरक्षि सेवा प्रशिक्षुभिः सह वार्ता कृता प्रधानमन्त्रिणा श्रीनरेन्द्र मोदिना भारतीय आरक्षि सेवा प्रशिक्षवः सतर्कतायै अप्रत्याशितैः सन्नद्धतायै च उक्ताः प्रधानमन्त्रिणा अद्य हैदराबादे सरदार वल्लभ भाई पटेल अकादम्यां सैन्य यात्रायां दृश्य श्रव्य सम्मेलन माध्यमेन वार्ता कृता गृहमन्त्रिणा अमित शाहेन उक्तं यत् प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः प्रेरणादायकेन भाषणेन निश्चितरूपेण देशस्य युव अधिकारिणां मनोबलं वर्धिष्यते सर्वान् युवा भारतीय आरक्षि सेवा अधिकारिणः शुभकामनाः प्रयच्छन् आशां प्रकटितवान् यत् ते देशस्य सुरक्षाम् अखण्डतां च सुनिश्चितं कृत्वा अत्यन्तेन समर्पणेन सह कार्यं विधास्यति प्रधानमन्त्रिणा श्रीनरेन्द्र मोदिना कोविड ऊनविंशतेः महारोगस्य समये आरक्षिभिः कृतानि कार्याणि श्लाघितानि प्रधानमन्त्रिणा मोदिना कोविड ऊनविंशतेः महारोगस्य समये आरक्षिभिः कृतानि कार्याणि श्लाघितानि प्रधानमन्त्री श्रीनरेन्द्र मोदी भारतीय आरक्षि सेवा दलस्य प्रशिक्षून् न्यगदत् यत् अप्रत्याशिताभिः घटनाभिः सतर्कता भवेयुः तान् निवारयितुम् सदैव सन्नद्धाः भवन्तु तैः बलं प्रदत्तं यत् युवानः दोषयुक्तेषु मार्गेषु न गच्छेयुः श्रीमोदिना आशा प्रकटिता यत् महिला आरक्षि अधिकारिणः अस्यां दिशि सम्यक् कार्यं कर्तुं शक्नुवन्ति प्रधानमन्त्री श्रीनरेन्द्र मोदी अद्य दृश्य श्रव्य सम्मेलनस्य माध्यमेन हैदराबादे भारतीय आरक्षि सेवायाः प्रशिक्षूणां दीक्षांत सैन्य यात्रां सम्बोधयन् आसीत् भारतीय आरक्षि सेवा प्रशिक्षुभिः द्विवर्षीयं दीर्घ प्रशिक्षणं प्रपूरितम् ईषु 28 महिलाः सन्ति सर्वान् सम्मिल्य 31 अधिक 100 प्रशिक्षवः अत्र सम्मिलिताः सन्ति रक्षामन्त्री राजनाथ सिंहः शंघाई संघटनस्य उपवेशने भारतस्य प्रतिनिधित्वं विदधाति रक्षामन्त्री राजनाथ सिंहः अद्य मॉस्को नगर्यां रूस देशस्य सशस्त्र बलानां मुख्यं क्रैस्तव धर्म मन्दिरं संग्रहालयस्य परिसरं च द्रष्टुं यातवान् श्री सिंहः रूसस्य त्रिदिवसीय यात्रायां मॉस्को नगर्यां अस्ति
श्री सिंह यह रूस देशस्य रक्षा मंत्रिणा जनरल सर्गेई शोइगुना सह मेलनं व्यदधात्। रक्षा मंत्री द्वितीय विश्व युद्धे विजयस्य 75 वार्षिक समारोहे शंघाई सहयोग संघटनस्य सामूहिक सुरक्षा संधि संघटनस्य स्वतंत्र देशानां च राष्ट्रमंडलस्य रक्षामंत्रीणां संयुक्त उपवेशने भागं गृहीष्यति। थल सेना प्रमुखः जनरल मनोज नरवणे व्यज्ञापयत् यत् पूर्वीय लद्दाखे वास्तविक नियंत्रण सीम्नि नास्ति सर्वं समीचीनम्। स्थिति तत्र चिंतनीया वर्तते। यद्यपि तेन स्पष्टं कथितं यत् भारतीय सेनायाः उच्चस्तरीयं मानसिकं बलं कीदृक् स्थितं सम्मुखीकृतं विजयते सज्जीभूतम्। वार्ताभिकरणैः सार्धं सम्भाषमाणः जनरल नरवणे प्रावोचत् यत् अत्र असामान्य स्थितिं संधार्य वयं पर्याप्त मात्रायां सुरक्षाबलानां प्रकल्पनं विहितवन्तः। यतो हि अस्मदीयं प्राथमिकं कर्म देशसंरक्षणं विद्यते। ध्येयम् अस्ति यत् सेनाप्रमुखः तत्रत्यं विवादस्थलं निकषा अवस्थापितानि सैन्यस्थात्राणि सम्प्राप्य अधिकारिभिः समं मन्त्रितवान्। सुरक्षा व्यवस्थायाः समीक्षापि तेन कृता आसीत्। भारत चीनयोर् मध्ये नैकधा समायोजितं उपवेशनस्य अनन्तरमपि समाधानं नैव समागतम् इति सन्दर्भम् आलक्ष्य असौ दुःखं प्राकाशयत्। पुनरपि समाश्वासितं यत् शान्तिप्रियं भारतं वार्तामाध्यमेन समस्या समाधानाय यथाशक्ति सर्वसंभवं च प्रयत्तिष्यते। देशे कोरोनातः स्वस्थता प्रतिशतता आहत्य 77.15 मिता संजाता अस्ति। अद्यावधि संक्रमणग्रस्ताः 30 लक्षतोपि अधिकं जनाः भूताः स्वस्थाः। विगते अहोरात्रे 950+660,000 कोरोना पीडिताः चिकित्सालयेभ्यः विमुक्ताः। स्वास्थ्य मंत्रालयेन प्रतिपादितम् अस्ति यत् स्वस्थीभूतानां मानांके प्रति अहनि परिष्कारः परिलक्ष्यते। मंत्रालयः स्पष्टीकरोत् यत् गते मासद्वये संक्रमणात् स्वस्थीभूतानां संख्या चतुर्गुणिता अस्ति संवृत्ता। परीक्षणाभिज्ञानोपचार परं प्रशासनस्य रणनीति परं कारणं हि देशे स्वस्थीभूतानां संख्या समेधिता। मृत्युमितिश्च अपचिता। देशे साम्प्रतं कोरोनातः संजाता मृत्यु प्रतिशतता अपचित्य 1.74 मिता वर्तते। विगतासु 24 होरासु मृत्युम् उपगताः 96.1 महामारी पीडिताः। इत्थम् अद्यावधि मृत्युम् उपगतानां संख्या आहत्य 270.4 जाता अस्ति। महाराष्ट्र आंध्र प्रदेश कर्नाटक तमिलनाडु उत्तर प्रदेश राज्येषु इदानीं 50% रोगिणः वर्तन्ते। देशे दिनद्वयात् अनारतं 70.11 लक्ष परीक्षणानि विधीयन्ते। 6-सदस्यीयं केन्द्रीयं दलं बिहार प्रदेशस्य जलौघग्रस्त क्षेत्राणां हानेः समीक्षां कृतवत्। बिहारे पीयूष गोयलस्य नेतृत्वे 6-सदस्यान्वितं केन्द्रीयं दलं एकं राज्ये जलौघ दुष्प्रभावितानां क्षेत्राणां तस्मात् संजात स्थितेश्च समीक्षां करोति इति वार्ताः।